मङ्गलश्लोकेन आरम्भं कुर्मः। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। इदानीं द्वितीयः विचारः। अत्र धनस्य मदः यः भवति तस्य दलनम् अथवा तस्य नाशनम् अत्र क्रियते एतस्मिन् विचारे इत्युक्ते एतस्मिन् अध्याये। अत्रापि कथाः भवन्ति। प्रथमविचारे यथा तेजोनिधेः कथा आसीत् तथा अत्रापि काचित् कथा भवति, किन्तु आरम्भे धनस्य दर्पः कीदृशः इति विषये किञ्चित् उच्यते, अनन्तरं कथायाः आरम्भः क्रियते। धनेन दर्पः किमयं नराणां लक्ष्मीकटाक्षाञ्चलचञ्चलेन यत्कन्धराबद्धमपि प्रयाति नैकं पदं कालगतस्य पश्चात्। धनेन दर्पः किमयं नराणां धनेन दर्पः अयं धनेन दर्पः इत्युक्ते धनकारणेन दर्पः इति। तत्र हेत्वर्थे तृतीया। धनेन यः अयं दर्पः नराणां जायते एतत् कीदृशम्, एतत् किम्, किमर्थं कीदृशः अयं दर्पः इति चेत् लक्ष्मीकटाक्षाञ्चलचञ्चलेन अनेन धनेन, येन धनेन ते दर्पम् अनुभवन्ति, ये दर्पं दर्शयन्ति नराः, तत् धनं कीदृशम् इति चेत् लक्ष्मीकटाक्षाञ्चलचञ्चलम्। लक्ष्म्याः कटाक्षः कटाक्षः इत्युक्ते तत्र नेत्रस्य अन्तभागः इत्युक्ते तद् यथा चञ्चलं भवति, नेत्रं तु सर्वदापि नेत्रस्य निमेषः क्रियते इति कारणेन नेत्रम् अतीव चञ्चलं भवति। तत्र लक्ष्म्याः कटाक्षः तु अतीव चञ्चलः इत्युक्ते लक्ष्म्याः कटाक्षाञ्चलम्, अञ्चलम् इत्युक्ते अन्तभागः इत्यर्थः। लक्ष्म्याः कटाक्षाञ्चलम् इव चञ्चलं यत् धनम् अस्ति, लक्ष्मीकटाक्षाञ्चलम् इव चञ्चलं लक्ष्मीकटाक्षाञ्चलचञ्चलम्। अत्र कर्मधारय समासः न तु बहुव्रीहि समासः, उपमानपूर्वपदकर्मधारयः। एवञ्च लक्ष्मीकटाक्षाञ्चलचञ्चलेन अनेन धनेन कथं नराः दर्पं प्राप्नुवन्ति, किमर्थं जनाः दर्पं प्राप्नुवन्ति। पुनः एतद् धनमपि कीदृशम् इति चेत् यत् कन्धराबद्धमपि प्रयाति नैकं पदं कालगतस्य पश्चात्। एतद् धनं कीदृशम् इत्युक्ते कन्धराबद्धमपि, कन्धर इत्युक्ते भुजं, भुजे एतद् धनं बद्धं चेदपि इत्युक्ते धनस्य स्यूतः तत्र भुजे संस्थाप्य बद्धः चेदपि तत् धनं कालगतस्य पश्चात् एकं पदम् अपि न प्रयाति। कालगतः इत्युक्ते कालवशात् मरणं प्राप्तवान् इत्यर्थः। यः कालगतः इत्युक्ते कालवशात् यः मरणं प्राप्तवान् अस्ति, तादृशस्य पश्चात् इत्युक्ते तादृशस्य पृष्ठतः तत् धनम् एकं पदमपि न प्रयाति, एकं पदमपि न गच्छति। सः धनं कन्धरायां बद्ध्वा स्थापितवान् चेदपि यदा सः मृतः भवति तदा तस्य पृष्ठतः धनम् एकं पदमपि न गच्छति। तादृशेन धनेन कथं वा एते जनाः दर्पं प्राप्नुवन्ति इति अत्र एवं प्रश्नः उत्थापितः। एवमेव धनस्य विषये इतोपि वदति। तत्र द्वितीयः श्लोकः। सुरक्षितं तिष्ठति निर्निमित्तम् अरक्षितं तिष्ठति दैवयोगात् स्थितं कदर्यस्य न चोपयुक्तं
उन्मत्तनृत्तोपममेव वित्तम् सुरक्षितं तिष्ठति निर्निमित्तम् धनं सुरक्षितं चेत् सम्यक् रक्षितं धनं कस्य धनं कदरीयस्य धनं कदरीयः इत्युक्ते कृपणः ग्रीडी इति आङ्ग्लभाषायां वदन्ति खलु तादृशः यः कदरीयः भवति तस्य धनं सुरक्षितं निर्निमित्तं तिष्ठति इत्युक्ते धनं सम्यक् रक्षितं चेत् कारणं विना तिष्ठति इत्युक्ते तेन किमपि प्रयोजनं न भवति इत्युक्ते विना कारणं तिष्ठति विना कारणम् इत्युक्ते अत्र विना प्रयोजनं निर्निमित्तम् इत्युक्ते निमित्तं विना इत्युक्ते अत्र प्रयोजनं विना निर्निमित्तं तत् तिष्ठति अरक्षितं दैवयोगात् तिष्ठति दैवयोगात् तिष्ठति इत्युक्ते अतीव कष्टेन तिष्ठति इत्युक्ते तत् धनं न तिष्ठति इत्यस्यैव सम्भवः अधिकः अतः अरक्षितं धनं दैवयोगात् तिष्ठति भाग्यवशात् तिष्ठति इत्युक्ते तस्य स्थितेः सम्भवः एव अल्पः स्थितं कदरीयस्य न चोपयुक्तम् उन्मत्तनृत्तोपममेव वित्तम् स्थितमपि धनं कदरीयस्य न च उपयुक्तं धनं स्थितमपि कदरीयस्य इत्युक्ते कृपणस्य उपयुक्तमेव न भवति कथमिव इत्युक्ते उन्मत्तनृत्तोपमम् उन्मत्तस्य नृत्तमिव इत्युक्ते तत्र किमपि स्वारस्यं नास्ति तेन किमपि प्रयोजनं नास्ति कस्यापि तेन सन्तोषः न भवति तादृशं भवति उन्मत्तस्य नृत्तं तादृशं भवति वित्तं तादृशं भवति धनम् इति अत्र विशेषरूपेण धनस्य विषये यदा वदति तदा कृपणाः कथं धनस्य संरक्षणं कुर्वन्ति अथवा धनविषये सर्वदा चिन्तयन्ति धनस्य इतोपि अर्जनं कर्तुम् इच्छन्ति किन्तु धनस्य उपयोगमेव न कुर्वन्ति तादृशानां कृते धनं कीदृशम् इत्युक्ते तादृशानां जीवने धनस्य मूल्यं किं धनस्य महत्त्वं किम् इति तद्विषये अत्र इदानीं विशेषरूपेण उच्यते अग्रे या कथा उच्यते सापि कथा कस्यचित् कृपणस्यैव सुरक्षितं तिष्ठति निर्निमित्तम् अरक्षितं तिष्ठति दैवयोगात् स्थितं कदरीयस्य न चोपयुक्तम् उन्मत्तनृत्तोपममेव वित्तम् कर्मोक्तिनर्मनिर्माणैः प्रातः प्रातः प्रधावतां धनं धनं प्रलपतां निधनं विस्मृतं नृणाम् कर्मोक्तिनर्मनिर्माणैः प्रातः प्रातः प्रधावताम् अत्र नर्म इति स्थाने मर्म इति पाठान्तरमपि दत्तं नर्म इत्युक्ते नर्मः अथवा नर्म इत्यस्य प्रियम् इत्यर्थः नर्म इति नकारान्तशब्दः प्रियम् इत्यर्थः नर्म इत्युक्ते नर्मनिर्माणैः इत्युक्ते प्रियस्य उत्पादनम् इत्यर्थः तत्र कर्मोक्ति नर्मनिर्माणैः इत्यस्ति पुनः पाठान्तरे कर्मोक्ति मर्मनिर्माणैः इति अस्ति तत्र अस्मिन् प्रसङ्गे तस्य अन्वयः कथम् इति चिन्तनीयं तत्र प्रातः प्रातः प्रधावतां धनं धनं प्रलपताम् इत्युक्ते अत्र एषः एतद् वक्तुम् इच्छति प्रातः प्रातः प्रधावतां प्रातः प्रातः एव तत्र धनस्य पृष्ठतः ये गच्छन्ति इत्युक्ते धनार्जनं कर्तुं ये उद्युक्ताः भवन्ति इत्युक्ते प्रातरारभ्य प्रातः प्रातः प्रधावताम् इत्युक्ते प्रातरारभ्य तदेव कार्यं कुर्वन्ति इति तात्पर्यम् प्रातः प्रातः धनस्य पृष्ठतः ये प्रधावन्ति धनं धनम् इति ये प्रलपन्ति तैः तेषां नृणां निधनम् एव विस्मृतम् इत्युक्ते कदाचित् ते मरणं प्राप्नुवन्ति इत्यपि तैः विस्मृतम् इति
निधनमेव तैः विस्मृतम्। इत्युक्ते कदाचित् वयं मरणं प्राप्नुमः तदा एतद् धनं प्रयोजनाय न भवति, अस्माभिः सह एतद् धनं नागच्छति इत्यपि तैः विस्मृतं, तथा ते धनस्य पृष्ठतः भवन्ति इति तात्पर्यं। तत्र कर्मोक्तिनर्मनिर्माणैः इत्यस्य तात्पर्यं किम् इति चिन्तनीयं। तत्र स्पष्टतया अन्वयः तत्र कथम् इति अन्वयः तत्र न सङ्गच्छते। पश्यामः। कर्मोक्तिनर्मनिर्माणैः प्रातः प्रातः प्रभावतां धनं धनं प्रलपतां निधनं विस्मृतं नृणाम्। अत्र तु श्लोकस्य तात्पर्यम् इदमस्ति, ये नित्यमेव धनस्य पृष्ठतः एव गच्छन्ति, सर्वदा धनं धनमिति तदेव चिन्तनं कुर्वन्तः भवन्ति, ते निधनम् एव विस्मृतवन्तः। इत्युक्ते कदाचित् अस्माकं मरणं भविष्यति, तत्र एतद् धनं प्रयोजनाय न भवति, अथवा वयम् एतद् धनं न नयामः इत्यपि ते विस्मृतवन्तः। विच्छाययोर्निर्व्यययोः कष्टक्लिष्टकलत्रयोः विशेषः क्लेशदोषस्य कः कदरीयदरिद्रयोः। कश्चित् कदरीयः अस्ति, इत्युक्ते तस्मिन् धनमस्ति किन्तु धनस्य उपयोगं कर्तुं सः न इच्छति, तस्य पुनः अन्यः कश्चित् दरिद्रः अस्ति, तस्मिन् वस्तुतः धनमेव नास्ति, तयोर्मध्ये वस्तुतः भेदः कः? द्वावपि क्लेशम् अनुभवतः, द्वयोरपि क्लेशदोषः अस्ति। इत्युक्ते क्लेशः इति कश्चन दोषः द्वयोरपि अस्ति, द्वयोरपि क्लेशम् अनुभवन्ति। किमर्थम् इत्युक्ते दरिद्रः धनं नास्ति इति कारणेन क्लेशम् अनुभवति, कृपणः धनमस्ति चेदपि तस्य उपयोगं कर्तुं न इच्छति, अतः सोऽपि कष्टेनैव जीवति। तर्हि तयोः मध्ये भेदः कः? कृपणस्य धनम् अस्ति चेदपि प्रयोजनं किं? तेन विद्यमानेन धनेन कं लाभं सः प्राप्नोति, किं प्रयोजनं प्राप्नोति? इत्युक्ते दरिद्रेण समानः भवति सः इति। विच्छाययोः निर्व्यययोः, द्वावपि विच्छायौ। विच्छायः इत्युक्ते तत्र छाया इत्यस्य कान्तिः इत्यर्थः। अत्र छाया इत्यस्य शैडो इत्यर्थः नास्ति, कान्तिः इत्यर्थः। द्वावपि दरिद्रः अपि विच्छायः, कदरीयः अपि विच्छायः एव। दरिद्रः विच्छायः किमर्थम् इत्युक्ते दरिद्रस्य धनं नास्ति इति कारणेन विच्छायः। कदरीयः किमर्थं विच्छायः इत्युक्ते सः धनस्य उपयोगं न करोति, अतः सोऽपि छायाहीनः, कान्तिहीनः, तेजोहीनः। अतः द्वावपि कान्तिहीनौ, तेजोहीनौ, छायारहितौ। पुनः निर्व्यययोः, द्वावपि निर्व्ययौ, इत्युक्ते व्ययं द्वावपि न कुरुतः। दरिद्रः व्ययं कर्तुं न शक्नोति, अतः न करोति। कृपणः व्ययं कर्तुं न इच्छति, अतः न करोति। अतः द्वावपि निर्व्ययौ। पुनः कष्टक्लिष्टकलत्रयोः, कष्टमित्युक्ते कष्टमिति वयं यद् वदामः, कष्टेन क्लिष्टौ। अत्र क्लिष्टः इत्युक्ते पीडितः इत्यर्थः, किन्तु क्लिष्टम् इति वक्तव्यं। तत्र कलत्रशब्दः अस्ति, कलत्रम् इत्युक्ते पत्नी इत्यर्थः वस्तुतः, किन्तु कलत्रम् इति शब्दः नपुंसकलिङ्गे भवति। यद्यपि पत्नीवाचकः शब्दः कलत्रम् इति, किन्तु नपुंसकलिङ्गे भवति। अतः कष्टक्लिष्टकलत्रयोः इत्युक्ते ययोः, इत्युक्ते कदरीयस्य दरिद्रस्य च द्वयोरपि पत्न्यौ कष्टेन क्लिष्टे एव भवतः, कष्टेन पीडिते भवतः। कदरीयस्य पत्नी अपि कष्टेन पीडिता भवति, दरिद्रस्य पत्नी अपि कष्टेन पीडिता भवति। किमर्थम् इत्युक्ते तत्र दरिद्रस्य धनमेव नास्ति इति कारणेन तस्य पत्नी कष्टेन
पीडिता भवति, कष्टेन क्लिष्टा भवति। कदरीयस्य धनमस्ति चेदपि सः उपयोगं कर्तुं न इच्छति इति कारणेन समानं कष्टं तस्य पत्न्याः अपि भवति। अतः द्वावपि कष्टक्लिष्टकलत्रौ, कष्टेन क्लिष्टे कलत्रे ययोः तौ कष्टक्लिष्टकलत्रौ कदरीयदरिद्रौ, तयोः कष्टक्लिष्टकलत्रयोः कदरीयदरिद्रयोः कः क्लेशदोषस्य कः विशेषः? तयोः क्लेशे कोऽपि भेदः नास्ति, विशेषः इत्युक्ते भेदः। द्वयोरपि क्लेशे कोऽपि भेदः नास्ति, द्वयोरपि क्लेशः समानः। इत्युक्ते द्वयोरपि धनम् उपयोगाय न भवति इति कारणेन क्लेशः उभयत्रापि समानः, कोऽपि भेदः नास्ति इति। च विच्छाययोः निर्व्यययोः कष्टक्लिष्टकलत्रयोः विशेषः क्लेशदोषस्य कः कदरीयदरिद्रयोः। ये धनादानसन्नद्धाः नेक्षन्ते निधनावधिं निन्दन्तो लुब्धतां तेषाम् अन्तेन्ये भुञ्जते धनम्। अन्ते तेषां का गतिः भवति इति एतेन श्लोकेन उच्यते। ये धनादानसन्नद्धाः, धनस्य आदाने एव सन्नद्धाः, सन्नद्धाः इत्युक्ते तत्रैव मग्नाः, तत्रैव रताः। कस्मिन् कार्ये? धनस्य आदाने। धनस्य आदानम् इत्युक्ते धनस्य प्राप्तिः, धनस्य सम्पादनम्। धनस्य आदाने, धनस्य सम्पादने एव ये सन्नद्धाः, ये रताः, ये संलग्नाः, ते निधनावधिं न ईक्षन्ते। ते तेषां मरणकालः सन्निहितः चेदपि तदपि ते न पश्यन्ति। तदानीमपि ते धनस्य अर्जने एव तत्पराः भवन्ति। निधनस्य अवधिमपि ते न ईक्षन्ते। इत्युक्ते तेषां मरणकालः सन्निहितः चेदपि ते तत्र अवधानं न कुर्वन्ति, तत् ते न लक्षयन्ति। अन्ततो गत्वा किं भवति? तेषाम् अन्ते इत्युक्ते तेषां यदा अवसानं भवति, तेषां यदा मरणं भवति, तदा अन्ये इत्युक्ते तस्य गृहजनाः अथवा तस्य बन्धुजनाः तत् धनं भुञ्जते। कथं भुञ्जते? तस्य लुब्धतां निन्दन्तः। एतावत्पर्यन्तम् एषः अस्मभ्यं धनं न दत्तवान्, एतावत्पर्यन्तम् एषः वृथा धनं सञ्चितवान्, किमपि प्रयोजनाय, कस्मिंश्चिदपि प्रयोजनाय एतद् धनं न अभवत् इत्येवं रीत्या तस्य लुब्धता इत्युक्ते तस्य कृपणता, लुब्धः इत्युक्ते कृपणः, लुब्धता इत्युक्ते कृपणता, कार्पण्यम् इत्युक्ते ग्रीड् इति यद्वदन्ति तत् लुब्धता इति। इत्युक्ते तस्य लुब्धतां निन्दन्तः अन्ये तस्य धनं भुञ्जते। भुञ्जते इति अत्र बहुवचने, भुङ्क्ते, भुञ्जाते, भुञ्जते इति। भुङ्क्ते इति तत्र एकवचनप्रयोगः। ये धनादानसन्नद्धा नेक्षन्ते निधनावधिं निन्दन्तो लुब्धतां तेषाम् अन्तेन्ये भुञ्जते धनम्। उक्तं परस्यामिषताम् अनुक्तं यत् यात्यदृश्यताम् हृदये शल्यतां धत्ते निधने धनिनां धनम्। निधनकाले धनिनां यत् धनमस्ति तत् शल्यतां धत्ते। शल्यता इत्युक्ते पीडा इत्यर्थः। शल्यतां धत्ते इत्युक्ते पीडां जनयति इति। उक्तं परस्य आमिषताम्, अनुक्तं याति अदृश्यताम्। इत्युक्ते अनुक्तं धनं
इत्युक्ते धनस्य विषये यदि अन्यान् सः न वदति तर्हि तत् धनम् अदृश्यतां गच्छति। यदि धनस्य विषये उक्तं तर्हि परस्य आमिषतां गच्छति। आमिषता इत्युक्ते इच्छा, दुराशा इत्यर्थः। एतत् प्रायः धनिनः एवं चिन्तयन्ति इति। अथवा धनी इति कारणेन तस्य धनं ये इच्छन्ति अन्ये तस्य बन्धुजनाः अथवा ये केपि तस्य धनं ये इच्छन्ति ते एतस्य धनेन आमिषतां प्राप्नुवन्ति इति कारणेन यदि स्वस्य धनविषये न उच्यते तर्हि तत् धनम् अदृश्यतां गच्छति। एवम् उभयतः अपि धनिनः सुखेन मरणं न प्राप्नुवन्ति इति। धनस्य विषये उक्तं चेत् बन्धुजनाः तत् धनं प्राप्तुम् इच्छन्ति, तत्र आमिषतां दर्शयन्ति। धनं नोक्तं चेत् धनं नष्टं भवति, अदृश्यतां गच्छति इति उभाभ्यामपि कारणाभ्याम् अन्तकाले धनिनः इत्युक्ते धनिकाः पीडया एव मरणं प्राप्नुवन्ति इति श्लोकस्य तात्पर्यम्। उक्तं परस्यामिषताम् अनुक्तं यात्यदृश्यतां हृदये शल्यतां धत्ते निधने धनिनां धनम् धनेन जीवितेनेव कण्ठस्थेन निरीक्षते पर्यन्तेऽप्यप्रकाशेन बन्धूनां मुखमातुरः। आतुरः कश्चित् कण्ठस्थेन जीवितेन इव पर्यन्तेऽपि अप्रकाशेन धनेन बन्धूनां मुखं निरीक्षते। इत्युक्ते सः बन्धूनां मुखम् अन्तिमक्षणे बन्धूनां मुखं कथं पश्यति इत्युक्ते कण्ठस्थेन जीवितेन इव। इत्युक्ते जीवितम् इत्युक्ते तस्य जीवनं कण्ठे स्थितम् अस्ति। जीवितम् इत्युक्ते जीवनं, तस्य जीवनं कण्ठे स्थितम् अस्ति। कण्ठे स्थितेन जीवितेन सः ईक्षते इत्युक्ते सद्यः एव सः मरणं प्राप्स्यति, तादृश्यां स्थितौ अस्ति। किन्तु पर्यन्तेऽपि तस्य धनम् अप्रकाशम् अस्ति। इत्युक्ते अन्तेऽपि सः तस्य धनविषये तस्य धनं कस्मै अपि न ददाति, दातुं न इच्छति। इत्युक्ते धनं कस्मै अपि दातुम् अनिच्छन् पर्यन्तेऽपि अप्रकाशेन धनेन निरीक्षते इत्यस्य अर्थः अन्तिमकालेऽपि धनम् अन्येभ्यः दातुम् अनिच्छन् सः बन्धूनां मुखं निरीक्षते इति। आतुरः इत्युक्ते रोगी इत्यर्थः। इत्युक्ते सः आतुरः, तस्य अन्तकालः आसन्नः, तथापि सः धनम् अन्यस्मै दातुं न इच्छति इति। धनेन जीवितेनेव कण्ठस्थेन निरीक्षते पर्यन्तेऽप्यप्रकाशेन बन्धूनां मुखमातुरः। यदर्जितं परिक्लेशैः अर्जितं यन्न भुज्यते विभज्यते यदन्तेऽन्यः कस्यचिन्मास्तु तद्धनम्। परिक्लेशैः यदर्जितं, पुनः अर्जितं यत् न भुज्यते। अर्जितं परिक्लेशैः, अत्यन्तकष्टेन तत् धनम् अर्जितं। धनार्जनाय महान् प्रयासः कृतः, अस्तु प्रयासं कृत्वा धनम् अर्जितवान्, किन्तु तत् धनं न भुज्यते, तस्य धनस्य उपभोगः नैव क्रियते। अन्ते तत् धनम् अन्यः विभज्यते। अन्यः विभज्यते इत्युक्ते अन्ततो गत्वा अन्येषु तद्धनं विभक्तं भवति। इत्युक्ते एषः अतीव कष्टेन अर्जितवान्,
सर्वदापि तत्र तत्र धनविषये एव चिन्तयन् सः धनम् अर्जितवान् अतीव कष्टेन। अर्जितमपि धनं सः न उपभुक्तवान्, अन्ततो गत्वा अन्येषु तद् धनं विभक्तं भवति। इत्युक्ते अन्ये तद् धनं प्राप्नुवन्ति। तादृशेन धनेन किं प्रयोजनं? कस्यचिन् मास्तु तद् धनं, तादृशं धनं कस्यापि मास्तु इति। तादृशं धनं नास्ति चेदपि समीचीनं। तादृशेन धनेन किमपि प्रयोजनं नास्ति इति। यदर्जितं परिक्लेशैः अर्जितं यन्न भुज्यते विभज्यते यदन्तेऽन्यः कस्यचिन्मास्तु तद्धनम्। विद्या विवादाय धनं मदाय प्रज्ञा प्रकर्षः परवञ्चनाय अत्युन्नतिर्लोकपराभवाय येषां प्रकाशस्तिमिरं हि तेषाम्। एतादृशाः ये सन्ति तेषां प्रकाशः अपि तिमिरं भवति। तिमिरम् इत्युक्ते अन्धकारः। इत्युक्ते प्रकाशः अपि तेषां कृते अन्धकारः इव। केषाम् इत्युक्ते येषां विद्या विवादाय भवति। तेषां विद्या कस्यापि प्रयोजनाय न भवति, स्वस्य प्रयोजनाय अपि न भवति, अपि तु केवलं विवादाय। ते केवलं विवादं कुर्वन्ति। तेषु या विद्या वर्तते तया विद्यया ते केवलं विवादं कुर्वन्ति। तेषां विद्या अन्धकारः इव। इत्युक्ते प्रकाशः अस्ति चेदपि अन्धकारः। अन्धकारे यथा जनाः जीवन्ति तादृशं जीवनं ते कुर्वन्ति। धनं मदाय, तेषु धनं यत् अस्ति तत् प्रयोजनाय न भवति। ते तस्य उपभोगं ते न कुर्वन्ति, किन्तु केवलम् अहङ्कारं कुर्वन्ति, दर्पं कुर्वन्ति। प्रज्ञाप्रकर्षः परवञ्चनाय, प्रज्ञा इत्युक्ते अत्र बुद्धिमत्ता इत्यर्थः, प्रतिभा बुद्धिमत्ता इति। तस्याः प्रज्ञायाः प्रकर्षः इत्युक्ते तेषु प्रकृष्टा प्रज्ञा अस्ति, प्रकृष्टा बुद्धिमत्ता अस्ति, प्रकृष्टा प्रतिभा अस्ति, किन्तु तस्याः प्रज्ञायाः उपयोगः कथं क्रियते? परवञ्चनाय, अन्येषां वञ्चनाय तस्याः प्रज्ञायाः उपयोगः क्रियते। अत्युन्नतिः लोकपराभवाय, अत्युन्नतिः इत्युक्ते तत्र उन्नतं स्थानम् अथवा उन्नतः अधिकारः अथवा उन्नतं कुलम् एवं यत्किमपि स्यात्, अत्युच्चं सामर्थ्यम् इति तेषां यत्किमपि अस्ति तत् अन्येषां पराभवाय, इत्युक्ते अन्येषां पीडनाय। केवलम् अन्येषां पीडनं तेन ते कुर्वन्ति। तेषां कृते प्रकाशः अपि तिमिरम् एव भवति। प्रकाशः अपि तेषां कृते अन्धकारः इव। तिमिरम् इत्युक्ते अन्धकारः। एवञ्च विद्या विवादाय धनं मदाय प्रज्ञा प्रकृष्टः परवञ्चनाय अत्युन्नतिर्लोकपराभवाय येषां प्रकाशस्तिमिरम् इति तेषाम्। अनन्तरम् अशान्तान्तस्तृष्णा धनलवणवारिव्यतिकरैः गतच्छायः कायश्चिरविरसरूक्षाशनतया अनिद्रा मन्दोऽग्निर्नृपसलिलचौरानलभयात् कदरीयाणां कष्टं स्फुटमधनकष्टादपि परम्। अधनकष्टात् इत्युक्ते धनं नास्ति इति कारणेन महोदय यू म्यूट। हरि ओम्। इदानीं अस्तु महोदय, श्रूयते। तत्र मध्ये अन्या दूरवाणी आगता, तथा जातम्। अस्तु अस्तु। ये निर्धनाः सन्ति, येषां धनं नास्ति, तेषां कष्टादपि कदरीयाणां कष्टम् इतोपि अधिकम्। किमर्थम् इति चेत् अत्र वदति अशान्तान्तस्तृष्णा। अन्तस्तृष्णा, अन्तस्तृष्णा इत्युक्ते अन्तरङ्गे विद्यमाना तृष्णा। तृष्णा इत्युक्ते धनमपेक्षितम् इति या अत्याशा भवति सा एव तत्र अन्तस्तृष्णा इति उच्यते। सा अन्तस्तृष्णा अशान्ता।
इत्युक्ते कदापि शान्ता न भवति, निरन्तरं सा तृष्णा तेषाम् अन्तरङ्गे भवति। तादृशाः किं कुर्वन्ति, धनलवणवारिव्यतिकरैः, धनं तेषां कृते लवणवारि इव। तत्र लवणवारि इत्युक्ते लवणयुक्तं जलम् इति। इत्युक्ते धनं लवणयुक्तं जलं यथेष्टम् अस्ति चेदपि तत् वयं पातुं न शक्नुमः। अस्माकं पिपासा भवति चेदपि वयं पातुं न शक्नुमः। एवञ्च कदर्याणां यत् धनमस्ति तदपि लवणजलम् इव। इत्युक्ते अस्ति चेदपि उपयोगः कर्तुं न शक्यते, अस्ति चेदपि तत् प्रयोजनाय न भवति। अतः धनं लवणवारि इव, अथवा धनम् एव लवणवारि, धनलवणवारि इत्युक्ते लवणजलम् इव भवति तेषां धनं, धनलवणवारि व्यति। अत्र व्यतिकरः इत्युक्ते अभावः इत्यर्थः। अत्र तु अत्र अभावः इत्युक्ते अत्र उपयोगः न क्रियते इति। इत्युक्ते धनस्य व्यतिकरेण, इत्युक्ते धनस्य उपयोगाभावेन कथमिव इत्युक्ते लवणवारिणः यथा उपयोगः न क्रियते तथा धनस्यापि उपयोगः न क्रियते इति कारणेन सः भवति गतच्छायः। क्षम्यतां, तत्र न अन्वयः एवं करणीयः, धनलवणवारि व्यतिकरैः अशान्तान्तः तृष्णा। इत्युक्ते धनरूपं लवणजलम् अस्ति चेदपि तेन तृष्णायाः शमनं न भवति, इत्युक्ते पिपासायाः शमनं न भवति। इत्युक्ते लवणजलम् अस्ति चेदपि तस्य व्यतिकरेण, इत्युक्ते तस्य उपयोगाभावेन, तस्य उपयोगः न भवति इति कारणेन तृष्णायाः शमनं न भवति। तथैव धनम् अस्ति चेदपि तस्य उपयोगः न क्रियते इति कारणेन तृष्णायाः शमनं न भवति। इत्युक्ते तृष्णा अशान्ता एव भवति, तृष्णा कदापि शान्ता न भवति। अपि च गतच्छायः इति अग्रे अन्वयः, गतच्छायः कायश्चिरविरसरूक्षाशनतया। तस्य कायः इत्युक्ते तस्य कदरीयस्य, तस्य कृपणस्य कायः गतच्छायः भवति, इत्युक्ते कान्तिहीनः। तस्य शरीरस्य छाया एव अपगच्छति, इत्युक्ते कान्तिः एव अपगच्छति। केन कारणेन, चिरविरसरूक्षाशनतया। चिरम् इत्युक्ते सर्वदापि, विरसरूक्षाशनतया, विरसं रूक्षञ्च भोजनं सः करोति। इत्युक्ते किमपि पौष्टिकम् आहारं न खादति, पुनः सः आहारः रसयुक्तः न भवति, इत्युक्ते रुचिकरः न भवति। तादृशम् आहारं सः खादति, तादृशम् आहारं सः अश्नाति। तेन कारणेन तस्य कायः गतच्छायः भवति। इत्युक्ते एतत् सर्वं सः कार्पण्यकारणेन करोति। तस्य यत् कार्पण्यमस्ति, तस्य या कृपणता अस्ति, तेन कारणेन सः एतत् सर्वं करोति। तेन तस्य कायः गतच्छायः भवति। अनिद्रा मन्दोऽग्निः नृपसलिलचौरानलभयात्। सः धनं संगृह्य स्थापितवान्, तस्य उपयोगं न कृतवान्। इदानीं तस्य धनस्य नाशः कदाचित् भवेदिति सर्वदा चिन्ता भवति।
तेन कारणेन तस्य अनिद्रा अपि भवति, सः निद्रामपि न प्राप्नोति। भयं केन कारणेन इत्युक्ते नृपकारणेन, अग्निकारणेन, सलिलकारणेन, चौरकारणेन, क्षम्यतां, तत्र मन्दोऽग्निः इति तस्य तस्य अनिद्रा भवति, तस्य अग्निः मन्दः भवति। अग्निः मन्दः इत्युक्ते तस्य जीर्णक्रिया सम्यक् न भवति, तस्य निद्रापि सम्यक् न भवति। तस्य कारणं किम् इति तत्र नृपसलिलचौरानलभयात्, नृपस्य भयात्, सलिलस्य भयात्, चौरस्य भयात्, अनलस्य भयात्। अनलः इत्युक्ते अग्निः, अत्र मन्दोऽग्निः इत्युक्ते तस्य अग्निः मन्दः भवति इति। अत्र अग्निः इत्युक्ते जठराग्निः इत्युक्ते यत् भुक्तं तत् जीर्णं न भवति, तस्य अग्निः मन्दः भवति। पुनः तस्य अनिद्रा अपि भवति, इत्युक्ते तस्य निद्रा सः निद्रां कर्तुं न शक्नोति। तस्य कारणं भयं, नृपात् भयं। नृपात् भयम् इत्युक्ते सः धनं सङ्गृहीतवान् इति कारणेन कररूपेण राजा धनं स्वीकुर्यात्। करः इत्युक्ते टैक्स्, टैक्स् रूपेण धनं राजा स्वीकुर्यात् इति नृपात् भयं। सलिलात् भयम् इत्युक्ते जलकारणेन धनं नश्येत्। पुनः चौरात् भयम् इत्युक्ते कश्चित् चोरयेत्, अथवा अनलात् भयम्, अग्निभयम्, अग्निना कदाचित् धनं दग्धं भवेत् इत्येवं सर्वप्रकारैः तस्य सङ्गृहीतस्य धनस्य विषये तस्य भयं भवति। इत्युक्ते तद्धनं नश्येदिति भयं भवति। तेन भुक्तम् अपि जीर्णं न भवति, निद्रा अपि न प्राप्यते। अतः कदर्याणां कष्टं स्फुटमधनकष्टादपि परम्। कदर्याणां यत् कष्टमस्ति इत्युक्ते कृपणानां यत् कष्टमस्ति तत् अधनानां कष्टादपि परम्। इत्युक्ते निर्धनानां यत् कष्टं तदपेक्षयापि अधिकम् इति ये दरिद्राः सन्ति तेऽपि कृपणानाम् अपेक्षया उत्तमाः, तेषां स्थितिः कृपणानाम् अपेक्षया उत्तमा भवति इति एतेन श्लोकेन उच्यते। अशान्तान्तस्तृष्णा धनधवलवारिव्यतिकरैः गतच्छायः कायस्थिरविरसरूक्षाशनतया अनिद्रा मन्दोऽग्निर्नृपसलिलचौरानलभयात् कदर्याणां कष्टं स्फुटम् अधनकष्टादपि परम् इत्युक्त्वा इदानीं कथायाः आरम्भं करोति। श्रावस्त्यां सार्थवाहोऽभूत् अर्थनाथ इवापरः नन्दो नाम निरानन्दः कीर्तनेनार्थिनामपि। सकदर्यः सदा सर्वजनस्योद्वेगः तुस्सहः मूर्धशायी निधानानां कालव्याल इवाभवत्। श्रावस्त्यां सार्थवाहः अभूत्। श्रावस्तिः इति कश्चन प्रदेशः, तत्र कश्चित् सार्थवाहः अभूत्। सार्थवाहः इत्युक्ते यः तत्र सार्थः इत्युक्ते तत्र किम् आङ्ग्लभाषायां कैरवान् इति पदमस्ति। इत्युक्ते प्राचीनकाले तत्र वाणिज्यार्थं
ये धनिकाः, ये वणिजः सन्ति, वणिजः आसन्, ते वाणिज्यार्थं यदा गच्छन्ति तदानीं समूहे गच्छन्ति स्म। पुनः तैः सह तत्र आयुधधारिणः अपि भवन्ति स्म। पुनः तैः सह अन्येपि कश्चन गणः भवति, इत्युक्ते अन्यत्र ये दूरप्रयाणं कर्तुम् इच्छन्ति ते एतैः सह भवन्ति। किमर्थम् इत्युक्ते तेपि एकाकिनः गन्तुं न इच्छन्ति। इदानीं कस्माचित् प्रदेशात् अन्यत् दूरप्रदेशं प्रति कश्चित् गन्तुम् इच्छति चेत् तदा एकाकी तस्मिन् काले तु यानव्यवस्था नासीत् इति कारणेन पादाभ्यां गन्तव्यं। पादाभ्यां गन्तव्यं चेत् तत्र एकाकिभिः गन्तुमपि न शक्यते। कदाचित् चोरभयं, लुण्ठाकानां भयम्, अतः समूहे गन्तव्यं। तादृशः समूहः कुत्र लभ्यते? ये एवं वाणिज्यार्थं वणिजः गच्छन्ति तेषां कश्चन गणः भवति, तेषां गणे एतेपि भवन्ति स्म, एतेपि तत्र गणे युक्ताः भवन्ति स्म। तत्र ते वणिजः, वणिजामपि कश्चन महान् गणः भवति, तत्र रक्षकाः अपि भवन्ति। पुनः तत्र सर्वविधाः जनाः तत्र भवन्ति। तेषां समूहः यः भवति, तत्र यानानि, तेषां यानानि भवन्ति, वस्तूनि भवन्ति, एवम् आहत्य यः समूहः भवति सः समूहः एव सार्थः इति उच्यते। सार्थवाहः इत्युक्ते एवं यः सार्थं नयति, सार्थं यः वहति सः सार्थवाहः इत्युक्ते तस्य प्रमुखः इत्युक्ते सः कश्चित् महान् धनिकः एव। एवञ्च श्रावस्त्यां सार्थवाहः कश्चित् अभूत्, अर्थनाथः इव अपरः, अपरः अर्थनाथः इव। अर्थनाथः इत्युक्ते कुबेरः, अपरः कुबेरः इव इत्युक्ते तावान् धनिकः इत्यर्थः। अपरः अर्थनाथः इव कश्चित् सार्थवाहः श्रावस्त्यामासीत्। नाम किं तस्य? नन्दः नाम, नन्दः इति तस्य नाम। नन्दो नाम कश्चित् सार्थवाहः आसीत्, किन्तु निरानन्दः। नन्दः इति तस्य नाम, किन्तु सः निरानन्दः आसीत्, तस्य कदापि आनन्दः नासीत्। कीर्तनेन अर्थिनामपि, अर्थिनां कीर्तनेनापि सः निरानन्दः भवति स्म इति। अर्थिनः इत्युक्ते याचकाः, याचकानां कीर्तनेन इत्युक्ते याचकाः आगताः चेदिति न, याचकानां विषये श्रुतं चेदपि सः असन्तुष्टः भवति स्म। इत्युक्ते सः कस्मै अपि किमपि दातुं न इच्छति स्म इति। अतः अर्थिनां कीर्तनेनापि, अर्थिनां तत्र नामस्मरणेनापि सः कुपितः भवति स्म। इति कुपितः भवति स्म इत्यपेक्षया सः असन्तुष्टः भवति स्म। तादृशः कश्चित् सार्थवाहः आसीत्, नन्दः, नन्दनामकः। श्रावस्त्यां सार्थवाहोऽभूत् अर्थनाथ इवापरः, नन्दो नाम निरानन्दः कीर्तनेनार्थिनामपि, सकदर्यः सदा सर्वजनस्योद्वेगदुस्सहः, मूर्धशायीर्घानानां कालव्याल इवाभवत्। सः कदर्यः, सः कृपणः आसीत्। सदा सर्वजनस्य उद्वेगदुस्सहः, सर्वेषां जनानाम् उद्वेगं तत्र उद्वेगेन दुस्सहः आसीदिति।
उद्वेगः इत्युक्ते चिन्ता इत्यर्थः अस्ति। उद्वेगः इत्यस्य आधुनिकभाषायां टेन्शन् इति वयं यद् वदामः सोऽपि अर्थः अस्ति। पुनः अन्येषां जनानां दुस्सहः आसीत् इत्युक्ते कोऽपि जनः तं सोढुं न शक्नोति स्म इति। सर्वेषां जनानाम् उद्वेगजनकः सर्वेषां जनानां दुस्सहः इत्येवम् अर्थः अत्र स्वीकरणीयः स्यात्। मूर्धशायी निधानानां निधानम् इत्युक्ते अत्र कष्टम् इत्यर्थः। कष्टानां मूर्धशायी आसीत् इत्युक्ते कष्टानां मूर्ध्नि सः शेते स्म, कष्टानाम् उपरि सः शयनं करोति स्म सर्वदापि। कालव्यालः इव अभवत्। कालव्यालः, व्यालः इत्युक्ते सर्पः इत्यर्थः। कालव्यालः इत्युक्ते कालसर्पः। कालसर्पः इव सः अभवत्। अत्र निधानम् इत्युक्ते प्रायः निधानम् इत्युक्ते निधिः इत्यर्थः। अत्र क्षम्यताम्, कष्टम् इति उक्तवान्। निधानम् इत्युक्ते निधिः इत्यर्थः। निधानानां मूर्धशायी इत्युक्ते सः सर्वदा धनस्य उपरि शयनं करोति स्म इति। एवं शयनं कः करोति इत्युक्ते निधीनां रक्षकः सर्पः एवं करोति। वयं शृणुमः खलु तत्र निधीनां रक्षणं सर्पः करोति इति। इत्युक्ते निधीनाम् उपरि सः शयनं करोति सर्पः। एतस्यापि तादृशी स्थितिः आसीत्। निधीनाम् उपरि सः शयनं करोति स्म। निधीनां मूर्ध्नि, निधानानां मूर्ध्नि शयनं सः शयनं करोति स्म। धनस्य उपरि शयनं करोति स्म, सर्पः इव, कालसर्पः इव। अनन्तरं कृत्वा समस्तं दिवसं धनानां निधानकुम्भीगणनाविधानम् सलाजपेयापलमानशीलम् अश्नाति रात्रावुदरं सशूलम्। कृत्वा समस्तं दिवसं धनानां, समस्तं दिवसं धनानां कुम्भीगणनाविधानम्। निधानकुम्भी इत्युक्ते यस्यां कुम्भ्याम् इत्युक्ते यस्मिन् कुम्भे, कुम्भी इति तत्र कुम्भः इत्यस्मिन् अर्थे। इत्युक्ते यस्मिन् कुम्भे धनं स्थाप्यते, यस्मिन् कुम्भे निधिः स्थाप्यते, तादृशं। तत्र कुम्भी इति ईकारान्तस्त्रीलिङ्गशब्दः स्वीकृतः। कुम्भी इति शब्दस्य प्रयोगः अन्यत्रापि श्रूयते। इत्युक्ते यत्र निधीनां स्थापनं क्रियते, निधीनां पूरणं यत्र क्रियते तादृशाः कुम्भाः। तादृश्यां कुम्भ्यां, तादृशीनां कुम्भीनां गणनां सः प्रतिदिनं करोति स्म। इत्युक्ते तस्य प्रतिदिनं तस्य मुख्यं कार्यं तत्। सर्वदापि सः धनस्य पात्राणि यानि सन्ति तेषां गणनां करोति स्म। अनन्तरं रात्रौ लाजपेयापलमानशीलम् अश्नाति। अत्र एतत् कीदृशः आहारः इति ज्ञातुं किञ्चित् कष्टम्। कदाचित् आयुर्वेदादिषु एतादृशानां शब्दानाम् अर्थः प्राप्येत, अन्वेष्टव्यं। यदा मया एतस्य अर्थः प्राप्यते तदानीम् अहं वदिष्यामि। तात्पर्यं किम् इत्युक्ते किमपि रुचिकरं भोजनं सः न करोति। आरोग्यकरं भोजनम् अथवा रुचिकरं भोजनं सः न करोति इति कारणेन रात्रौ सशूलम् उदरं सः खादति इति। इत्युक्ते
सशूलम् इत्युक्ते वेदनासहितं पीडासहितम् इत्यर्थः। इत्युक्ते एवं भक्षयति इति कारणेन तस्य उदरं सर्वदा पीडितं भवति स्म इति। पुनः सः कीदृशं भोजनं करोति इत्यस्य विवरणम् अग्रेपि उक्तं। निर्व्यञ्जनं निर्लवणं विनष्टम् अमृष्टपाकं विनिविष्टकष्टम् अदृष्टहासं व्ययसन्निरोधात् तस्याभवत् वेश्म सशोकमूकम्। तस्य गृहं सशोकमूकं जातं, शोकेन सहितं मूकं जातं। तस्य वेश्म, वेश्म इत्युक्ते गृहं, वेश्मन् इति शब्दः नकारान्त नपुंसकलिङ्गशब्दः। निर्व्यञ्जनं निर्लवणं विनष्टम् अमृष्टपाकं। मृष्टपाकं न, मृष्टम् इत्युक्ते रुचिकरम् इत्यर्थः। अमृष्टपाकं पुनः निर्व्यञ्जनं व्यञ्जनरहितं। व्यञ्जनम् इत्युक्ते तत्र रुचेः वर्धकानि वस्तूनि। वयं मसाला इति वदामः खलु, तादृशम्। इत्युक्ते मसाला इत्येव न, आहत्य रुचेः वर्धकं यत्किमपि द्रव्यं यत्किमपि वस्तु तादृशं कदापि तस्य भोजने न भवति स्म। अतः निर्व्यञ्जनं निर्लवणं लवणरहितं भवति, विनष्टं तत् रुचिकरं न भवति, नष्टं भोजनं करोति स्म। विनिविष्टकष्टम्, एतत् सर्वं विनिविष्टकष्टम् इत्यादि तस्य वेश्म इति अग्रे यदस्ति तेन सह अन्वेति। इत्युक्ते तस्य वेश्म विनिविष्टकष्टम् आसीत्, इत्युक्ते तत्र कष्टं निविष्टम् आसीत् सर्वदा। इत्युक्ते सर्वदा तत्र तेन कष्टं स्थापितं भवति स्म इति। तेन स्थापितम् इत्युक्ते तत्र एतेन कारणेन तत्र सहजतया कष्टम् आसीत्, कष्टं भवति स्म। अदृष्टहासं व्ययसन्निरोधात्, पुनः अदृष्टहासं, तस्य वेश्म कीदृशं भवति स्म इत्युक्ते अदृष्टहासं भवति स्म। तस्य वेश्मनि कदापि हासः एव न दृश्यते स्म। पुनः केन कारणेन व्ययसन्निरोधात्, कदापि सः धनस्य व्ययमेव न करोति स्म इति कारणेन तस्य गृहम् एतादृशं भवति स्म। सशोकमूकं, शोकेन सहितं मूकं भवति स्म इति तस्य स्थितिः एतादृशी आसीत्। निर्व्यञ्जनं निर्लवणं विनष्टम् अमृष्टपाकं विनिविष्टकष्टम् अदृष्टहासं व्ययसन्निरोधात् तस्याभवद्वेश्म सशोकमूकम्। अस्तु, अग्रिमं वयम् अग्रिमकक्षायां पठामः। इदानीम् अत्र केऽपि सन्देहाः सन्ति चेत् पृच्छन्तु। तत्र द्वित्रेषु स्थानेषु सन्देहः ममापि अस्ति। तत्र तस्य स्पष्टम् उत्तरं ज्ञातव्यं चेत् उदाहरणार्थं पूर्वः श्लोकः, तत्र तस्य भोजनं कीदृशमासीत् इति तत्र अस्ति खलु पदं, तत्र तस्य अर्थः कः इति ज्ञातव्यम्, अन्वेष्टव्यम्। अन्यत्र कुत्रापि सन्देहः अस्ति चेत् पृच्छन्तु। महोदय, लाजिपेय इत्युक्ते पूर्वं कुत्रापि पठितं मया। यथा वयं होमं कुर्मः तथा
हिन्दीभाषायां मुर्मुरा इति वदामः खलु, लाजिपेयानि स्थाप्यन्ते इति, तादृशं द्रव्यं। लाजाः इत्युक्ते सत्यं तत्र तदेव तत्र होमादिषु उपयोगं कुर्वन्ति खलु, पूजायां होमादिषु लाजाः इति तत्तु प्रसिद्धमेव, किन्तु तत्र यत् समस्तपदं पूर्णमुक्तं समग्रस्य समस्तपदस्य तत्र अर्थः कः इति द्रष्टव्यम्। कुत्रापि प्राप्तं चेत् भवन्तः वक्तुं शक्नुवन्ति। किमिति? अन्यः निधनम् इत्युक्ते मरणं खलु महोदय? निधनम् इत्युक्ते मरणं, निधानम् इत्युक्ते निधिः इति। तर्हि अनादिनिधनः इति वदामः, तत्र आदिः नास्ति, अनन्तरं अनादिनिधनम् इत्युक्ते आदिः अपि नास्ति निधनम् अपि नास्ति इत्यर्थः। तत्र अकारः इति निषेधार्थकं निधनस्य कृते अपि भवति। सत्यं सत्यं सत्यं। तत्र आदिश्च निधनञ्च आदिनिधने इति कृत्वा न आदिनिधने यस्य सः न विद्येते आदिनिधने यस्य सः अनादिनिधनः इत्येवं करणीयं तत्र। अतः तत्र आदिश्च निधनञ्च आदिनिधने इति तत्र द्वन्द्वसमासः करणीयः। तत्र द्वन्द्वसमासात् पूर्वं वा भवतु द्वन्द्वसमासानन्तरं वा यत्किमपि प्रयुक्तं चेत् तत्र समासे यावन्ति पदानि सन्ति तैः सर्वैः सह अन्वयं प्राप्नुवन्ति। अस्तु महोदय, धन्यवादः। अन्यः कोऽपि प्रश्नः? महोदय, अन्यं प्रश्नं कमपि पृच्छामि वा? यथा अस्तु अस्तु। त्रिशङ्कुः आसीत् खलु, त्रिशङ्कोः शापः भवति, इन्द्रः शप्तवान्, अवाक्षिराः भूत्वा भूमौ पतयति शप्तवान्। तत्र अवाक्षिराः इति, अवाक् इत्युक्ते यस्य वाक् नास्ति सः अवाक् खलु, परन्तु तत् अत्र तु अवाक् इति शब्दस्य स्वरूपमेव भिन्नम्। अवनतं शिरः यस्य सः, सत्यम्, अवनतम् इति। तत्र प्राक्, प्रत्यक्, अवाक्, उदक् इत्येवम् एतादृशाः शब्दाः ये सन्ति, तत्र अवाक् इति तादृशः शब्दः सः। तत्र वाच् इति शब्दः नास्ति, तत्र अवाक् इत्यत्र अवाञ्च् इति प्रातिपदिकम्। तस्य नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने अवाक् इति भवति। वाक् इति शब्दं स्वीकृत्य नञ् इत्यनेन सह समासः कृतः चेत् अवाक् इति भवति, तद् भिन्नमेव। तत्र नञ् इति अव्ययं, वाक् इति शब्दः, तयोः तत्र समासः कृतः, तत्पदमेव भिन्नम्। अत्र तु अव इत्युपसर्गपूर्वकः अञ्च् धातुः, तत्र न इति इत्युक्ते नञ् इति अव्ययं, तदव्ययं पुनः वाक् इति शब्दः इत्युक्ते सः इत्यस्मिन् अर्थे अवाक् इति शब्दः कीदृशः इत्युक्ते तत्र नञ् इति अव्ययं भवति, पुनः वाक् इति शब्देन सह तस्य समासः क्रियते। अव इत्युपसर्गपूर्वकः अञ्च् धातुः, अवाञ्च् इति तत्र नाम निष्पद्यते तेन। अवाक्
तस्य नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने, यतोहि अग्रे किमस्ति अवाक्षिरः इत्यस्ति वा? अवाक्षिराः त्रिशङ्कुः। अवाक्षिराः, अवाक्षिराः, अवाक्षिरः यस्य सः अवाक्षिराः इति। तत्र अवाक् इति शब्दस्य अवनतम् इत्यर्थः। तर्हि अञ्च् धातोः अर्थः कः महोदय? केवलम् अञ्चति इति शब्दस्य गच्छति इत्यर्थः, किन्तु तत्र अवाञ्चति, किन्तु अवाञ्चति इत्यपि क्रियापदरूपेण न प्रयुज्यते, अवाक् इति नामपदरूपेणैव तस्य प्रयोगः। यथा प्राक्, प्रत्यक्, उदक् इत्यादयः शब्दाः प्रयुज्यन्ते, तथैव अवाक् इत्यपि। डौन्वर्ड्स् इति तस्मिन् अर्थे तत्र अवाक् इति। अस्तु महोदय, बहु धन्यवादः। महोदय, अहं किञ्चित् तत्र एव अंशधातुरेव गति अर्थे एव, परन्तु अव उपसर्ग आगमनेन तस्य तिर्यक् गमनं, व्यतिरेकदिशायां गमनम् इत्यपि वक्तुमर्हम्। अत्र त्रिशङ्कु अस्मिन् स्थाने अर्थात् अवनतः शिरः व्यतिरेकदिशायाम् अर्थात् भूमौ भूमि स्थाने तस्मिन् पक्षे शिरः स्थापयित्वा, यथा वयं तु भूमौ पादौ स्थापयित्वा एव चलामः गमनं, परन्तु तत्र अवनतशिरः आपोजिट् शिरं स्थापयित्वा यस्य गमनं भवति तत्र एव त्रिशङ्कु स्थितिर् इति उच्यते किल? इत्युक्ते सः तत्र त्रिशङ्कोः प्रकरणम् एवमस्ति, तस्य शिरः अधोमुखम् आसीत्, तेन रूपेण सः पतति स्म इति। इत्युक्ते तत् प्रसङ्गानुसारं तत्र अवाक्षिराः इत्यस्य तादृशः अर्थः प्राप्यते। तदेव भगिनी, भवती अवगतं किल? आं भगिनि, अवगच्छामि। धन्यवादः। अस्तु। अन्यत् किमपि प्रष्टुमिच्छन्ति वा? महोदय, दर्पदलन पुस्तकस्य दर्शनं कथं न भवति? किमर्थं न दर्शयन्ति? तत् अत्र शेर् करणीयम् इति वा? आम्, तद् क्वचित् गतं मम, तद् न उद्घाट्यते। प्रतिवासरे तद् मन्ये। Shailaja, so today for some reason I was not. I usually share every week, but this week for some reason I was not able to see that option share the tab. It is only showing the option share the screen. So I did not share. गतवारे अपि न आसीत् तत् किमपि मन्ये पूर्वं मम आगमनात् पूर्वं किमपि उक्तं वा अथवा last week it was shown actually, others were able to see. I don't know if you had any problem, but others were able to see. But this week I did not share because some settings might have changed. I'm not able to see that option for sharing. न तत्र शैलजा भगिनी, तत्र तस्य पुस्तकं तु तत्र गणे स्थापितमस्ति, अथवा आवश्यकं चेत् भवत्यै I sent her already, Mahodaya. Aham preshitavati. भवती तत् पुस्तकं परन्तु तत् क्वचित् अस्ति, वाट्सप् मध्ये क्वचित् अस्ति, तद् प्रतिवारं उद्घाट्य दर्शनीयं वर्तते। तद् एषा प्रतिवारं दर्शयति किल तस्य
तदेव तत् पुस्तकं पृथक् उद्घाट्य पश्यति चेत् समीचीनम् इत्युक्ते तत्रैव आनुकूल्यम् अधिकम् अत्र तु कदाचित् शक्यते चेत् भगिनी दर्शयेत् अन्यथा भवती पृथगेव तत् पुस्तकम् उद्घाट्य पश्यति चेत् समीचीनम् मम कृते अपि आवश्यकं महोदय पुस्तकं प्रेम्णता वदामि मम कृते अपि पुस्तकम् आवश्यकमस्ति पुस्तकं न PDF रूपेण अहं तत्र स्थापितम् अस्तु अहं न सा नास्ति समूहे नास्ति प्रेमलता भगिनी सत्यं सत्यं सा समूहे नास्ति अहं तत्र भगिन्याः तत्र एकं ग्रूप् अस्ति प्रेमलता भगिन्याः तत्र अहं स्थापयिष्यामि अस्तु महोदय अथवा नमस्कारः महोदय अहं श्रीचक्री वदामि वदतु वाट्साप् ग्रूप् मध्ये मां अस्मानपि तत्र योजयतु तेन किं भवति यदा कदापि वर्गः नास्ति वा किमपि एतादृश किमपि सूचना दातव्यम् अस्ति चेत् वयमपि तत्र ज्ञातुं शक्नुमः किल तेन कारणेन तत्र गणे योजयतु अस्मानपि इतः यूस्तन्तः अहं श्री विहाय अन्यत् कोऽपि न आगच्छति इति चिन्तयामि वयम् आवामेव स्तः इति चिन्तयामि अहम् अस्तु अहं संख्यां श्रीवाणी भगिन्यै संख्यां दास्यामि अस्तु योजयामः तत्र अत्र चाट् मध्ये अहं स्थापयामि अस्तु भगिनी अहं पश्यामि अस्तु अहं संख्यां दास्यामि भगिन्यै धन्यवादः महोदय धन्यवादः महोदय अस्तु तर्हि शान्तिमन्त्रेण समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 अग्रिमसप्ताहे पुनः मिलामः शुभरात्रिः धन्यवादः महोदय धन्यवादः महोदय शुभरात्रि शुभरात्रि